गङ्गातरङ्गरमणीयजटाकलापम् गौरीनिरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिम् भज विश्वनाथम् वाराणसीपुरपतिम् भज विश्वनाथम्। नमः सर्वेभ्यः, अहम् अस्मि राजनः। अस्याः कक्षायाः भवतां सर्वेषां स्वागतं वर्तते। इदानीम् अहं भवन्तः समक्षे तर्कभाषा प्रकरणग्रन्थं प्रस्तुतयामि। न्यायशास्त्रस्य तर्कभाषा प्रकरणग्रन्थं प्रस्तुतयामि। भवन्तः सर्वे ध्यानेन शृण्वन्तः। श्रीकेशवमिश्र प्रणीताः तर्कभाषाः मङ्गलाचरणं प्रस्तुतयामि। भवन्तः सर्वे ध्यानेन शृण्वन्तः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्तयुक्तन्विततर्कभाषा प्रकाशयते तस्य